क्षीरेण स्नपयामि। ॐ दधिग्रापुन्नो अकारिशं जिष्णोरस्यस्य वाजिनः सुरभिनो मुकारत्पर्ण आयुगं शितारिषत् इति दध्ना स्नपयामि। ॐ शुक्रमसि ज्योतिरसि तेजोसि देवो वस्तुपुनः त्वच्छिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः इति आज्येन स्नपयामि। ॐ मधुवातारुदायते मधुक्षरन्ति सिन्धवः माद्भिन्नः सन्तोषधिः मधुनक्तमुतोषसि मधुमत्वाद्धिवगं रजः मधुद्वौरस्तु न पिता मधुमाम्नो वनस्पतिगम् अस्तु सूर्यः माध्विर्गावो भवन्तु नः इति मधुना स्नपयामि। ॐ स्वादुपवनस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागम् अदाभ्यः इति सर्करेण स्नपयामि। या फलिमीर्या फला पुष्पयाश्च पुष्पिणीः बृहस्पति प्रसूतस्तानो मुचन्वगंहसः इति नारिकेलफलोदकेन स्नपयामि। ॐ नमस्ते रुद्रमन्यवभूतोत ईशवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। या तैषस्तिवतमा शिवं बभूव ते धनुः शिवा शरव्याय तव तयानो रुद्रनुडया या ते रुद्रशिवा तनूरघोरा पापकासिनी तया नस्तनुवासन्तमया गिरिशान्ता विचाकसीः यामिषुं गिरिस्सन्तहस्ते विवर्षस्तवे शिवां गिरित्रतां कुर्माहि गुंसिः पुरुषं जगत् अध्यवोचदविभक्ता प्रथमो दैव्योऽभिषत् अहीपुश्च सर्वाचम्भयस्तरवाच्च यातु धन्योधराची परातु असौ यस्ताम्रो अरुण उत बभ्रुः सुमङ्गलः ये चैनक्वं रुद्रा अभितो दिशोश्रितः सहस्रसो अवेशा गुंभेड ईमहे असो यो वर्षपतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदुषन्नोदहार्यः सा द्रष्टो मृडयातिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये सत्त्वानोऽहं तेभ्यो अङ्करं नमः प्रमुञ्च धन्वस्त्वमुभयो रातराज्ञो राज्यामः यास्यते हस्तिखवा पराता भगवो वप विज्यं धनुः कपर्दिनो विशल्यो बाणवा उत अन्यशन्नस्येषव आभिरस्य निषण्णदिः याते हेतुर्नीरुश्च नहस्ते बभूवते धनुः बोलो तयास्मानम् आप बोलिए पूरा नहीं आता। नहीं आता। नमस्ते अस्तु भगवद्विश्वेश्वराय महादेवाय त्रयंबकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यबाहवे सेनान्ये दिशाञ्चापतये नमो नमो वृक्षेभ्यो हरिकेभ्यः पशूनां पतये नमो नमः सस्पिग्निराय त्विषीमते पतीनां पतये नमो नमः बब्लूसाय विव्याधिनेनानां पतये नमो नमः हरिकेशाय परिपुष्टानां पतये नमो नमः भवस्य हेचे जगतां पतये नमो नमः रुद्राय तथाविने क्षेत्राणां पतये नमो नमः सूताय हरिणाय वनानां पतये नमो नमः रोहिताय स्तपतये वृक्षाणां पतये नमो नमः मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमः भुवन्तये वारिवस्तुदा औषधीनां पतये नमो नमः उच्चे घोषाय क्रन्धयते पतीनां पतये नमो नमः कृत्स्नवीताय धावते सत्त्वनां पतये नमः नमसहमानाय निव्याधिन आव्याधिनीनानां पतये नमो नमः ककुभाय निषङ्गिणे स्तेनानां पतये नमो नमः निषङ्गिणेषु धीमते तस्कराणां पतये नमो नमः वैच्छिते परिवैच्छिते स्थायूनां पतये नमो नमः
निचैरवे परिचरायारण्यानां पतये नमो नमः सृकाभिभ्यो जिषूगुंसभ्यो मुष्णतां पतये नमो नमः सिंहभ्यो नक्तं चरभ्यः कृतान्तानां पतये नमो नमः वुष्णीषिणे गिरिचराय कुलूचिनां पतये नमो नमः इषुमभ्यो धन्वारिभ्यश्च वो नमो नमः आतन्वनेभ्यः प्रतिपदानेभ्यश्च वो नमो नमः आयच्छभ्यो विसृजभ्यश्च वो नमो नमः स्वेभ्यो विद्यभ्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभाभ्यो जाग्रतभ्यश्च वो नमो नमः स्तिष्ठाभ्यो दावदभ्यश्च वो नमो नमः सभाभ्यो सभापतिभ्यश्च वो नमो नमः अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः आव्याधिनीभ्यो विविच्छन्तिभ्यश्च वो नमो नमः भुगणाभ्यसृगुंहतिभ्यश्च वो नमो नमः गृत्सेभ्यो गृत्सपतिभ्यश्च वो नमो नमः व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः क्षुल्लकेभ्यश्च वो नमो नमः रदिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमः क्षत्रुभ्यः संग्रहीतृभ्यश्च वो नमो नमः स्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुकृभ्यो गर्भकृभ्यश्च वो नमो नमः मृगयुभ्यः स्वनेभ्यश्च वो नमो नमः स्वेभ्यः स्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च सितिकण्ठाय च नमः कवर्धिने च युक्तकेशाय च नमः सहस्राक्षाय च सकधन्वने च नमो गिरिसाय च शिबिविष्टाय च नमो मीडुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृत्ताय च समृद्ध्वने च नमो अग्र्याय च प्रथमाय च नमः आसिवे चाजिराय च नमः शीघ्रियाय च सीभ्याय च नमः भूपाय च चास्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च गल्भाय च नमो जगन्याय च बुद्धियाय च नमः सोभ्याय च प्रतिसर्याय च नमः याम्याय च क्षेम्याय च नमः गुरुवाय च कल्याय च नमः श्लोक्याय च चावसान्याय च नमो वन्याय च कक्षाय च नमः स्रवाय च प्रतिस्रवाय च नमः आशुषेणाय चासुरधाय च नमः सूराय च चाभिन्दते च नमो वर्मिणे च वरूधिने च नमो बिल्विने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो कृष्णवे च प्रेमसाय च नमो दूताय च प्रेहिताय च नमो निषङ्गिने च श्रुतिमते च नमस्तीक्षेषवे चायुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीत्याय च नमः सूद्याय च सरस्याय च नमो नाद्याय च वैसन्ताय च नमः कूप्याय च चावट्याय च नमो वर्षाय च चावर्षाय च नमः मेघ्याय च विद्युत्याय च नमः ईद्रियाय च चातप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च
नमः साम्राय च चारुणाय च नमः स्निग्धाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च नमः शिवाय च शिवतराय च ఇప్పుడు పెట్టొద్దులేండి తర్వాత नमः पार्याय च चावार्याय च नमः प्रकरणाय च चोत्तरणाय च नमः आचार्याय च चालाद्याय च नमः शिष्याय च पेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः हिरण्याय च प्रभृत्याय च नमः सिक्किगंसिलाय च क्षयणाय च नमः कबर्धिने च पुलस्तये च नमो गोष्ठाय च गृह्याय च नमः स्थल्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च नमो हृद्याय च निवेश्याय च नमः पगुंसव्याय च रजस्याय च नमः शिष्याय च हरित्याय च नमः लोप्याय च चोलोप्याय च नमः उर्वाय च सुर्माय च नमः पर्णाय च पर्णसिद्ध्याय च नमो पगुरमाणाय च विघ्नुते च नमः किदते च प्रकिदते च नमः वक्तिर्केभ्यो देवानागुं हृदयेभ्यो नमो वीक्षिणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनीतकेभ्य नमः आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रनीललोहित येषां पुरुषाणामेषां पशूनामाभिर्मो रोमो येषां किञ्चनाममत् या ते रुद्रशिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी तया नो मृडजीवसे इमागुं रुद्राय तवसे कबर्धिने क्षयद्वीराय प्रभरामहे मतिं यथा न समसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन् अनातुरं मृडानो रुद्रोतनो मयस्कृति क्षयद्वीराय नमसा विधेमते यश्चञ्चयोश्च मधुराय जेपिता तदस्यामातवरुद्रप्रणीतो मानो महान्तमुदमानो अर्भकं मान भुक्षन्तु मुदमानभुक्षितं मानो वदिपितरं मोदमातरं प्रियमानस्तनुवा रुद्ररीरिषः मानस्तोकेतनयो मान आयुषी मानो गोषो मानो अश्वेषु रीरिषः वीरान्मानो रुद्रभामितो वधिर्हविष्मन्तो नमसा विधेमते आराते भोग्नमुतपूरुषस्ने क्षयद्वीराय सुम्नमस्मिते పట్టుకోండి నేను వెళ్తా रक्षाजनो अधिजदेवभूत्याराजन शर्मयत्सविवर्हाः स्तुहि सुतं दत्तसदं युवानं मृगन्न भीममुपहर्तमुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेनाः परिणो रुद्रस्य हेतुर्भुनक्तु परित्येषस्य दुर्मतिरघायोः अवस्थिरामगवद्भनुष्वमीव स्तोकाय तनयाय मृडया मीडुष्टमशिवतमशिवो नः सुमाना भव परमे रुक्ष आयुधं निधाय कृत्तिं वासान आचरति नाकं विद्गदावहि इतिर्गविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगं केतयो अन्यमस्मिन् वपन्तु ताः सहस्राणि सहस्रदा बाहुवोस्तव हेतयः ताशामीशानो भगवः पराचीनामुखाकृति सहस्राणि सहस्रो ये रुद्रादिभूम्यां तेषां सहस्रयोजनेव धन्वामि तन्मसि अस्मिन् महत्यर्णवे अन्तरिक्षे
क्षमाचराः नीलग्रीवासितिकण्ठा दिवगं रुद्रा उपस्थिताः ये वृक्षेषु सस्निग्धिरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकानः कपर्दिनः ये अनेषु विविच्यन्ति पात्रेषु पिबतो जनान् ये पदां परिरक्षय अरिलवृधाय गिरः ये तीर्थानि प्रचरन्ति सुखावन्तो निषङ्गिणः या एतावन्तश्च भूयागुंसश्चरितो रुद्रा वितस्तिरे तेषां सहस्रयोजनेव धन्वानि तन्वसि नमो रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषां मन्नं वातो वर्षमिषवस्तेभ्यो दश प्राचीदश दक्षिणादश प्रातीचीदशोदीचिदशोध्वस्तेभ्यो नमस्ते नो मृडयन्तु तेयम् विष्मा यष्टिनो द्वेष्टितं वो जल्पे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उद्वारकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सुयामोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु। तमुस्तिः यस्विषु सुधन्वायो विश्वक्षयति भेषजस्य यक्ष्वामहे सौमनसाय रुद्रं नमो विद्धेवमसुरं भुवस्य अयं मे अस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो अयं शिवाभीषणः या एते सहस्रमयुतं पासां मृत्यो मर्या हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्युवे स्वाहा मृत्युवे स्वाहा प्राणानां ग्रन्थिरसि रुद्रो माविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युन्मे पाहि ॐ शान्ति शान्ति शान्तिः। ॐ अग्ना विष्णु सजोषसे मा वर्धन्तु वाङ्गिरः भूर्मैर्वाजे विरागतं वाजिष्ठ मे प्रसवश्च मे प्रेतिश्च मे पृष्टिश्च मे धृतिश्च मे क्रतुश्च मे श्लोकश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तञ्च माधिकञ्च मे वाक्च मे मनश्च मे चित्तञ्च मे स्तोत्रञ्च मे दक्षञ्च मे वरञ्च मा ओजश्च मे सहश्च मे आयुश्च मे जराच मा आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्वानि च मे परुषिञ्च मे शरीराणि च मे ज्येष्ठञ्च मा आधिपत्यञ्च मे मन्यश्च मे भामश्च मे मञ्च मे भञ्च मे जयमा च मे महिमा च मे वर्मा च मे कृमा च मे वर्मा च मे धाविरा च मे बुद्धञ्च मे बुद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगच्च मे धनञ्च मे वसश्च मे द्विषिश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिन्यमानञ्च मे सुप्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भविष्यञ्च मे सुगञ्च मे सुपदञ्च मे रुक्तञ्च मे रुद्धिश्च मे कृप्तञ्च मे कृप्तिश्च मे मतिश्च मे सुमतिश्च मे सञ्च मे मयश्च मे प्रियञ्च मे मेनुकामाश्च मे कामश्च मे सौमनश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रव्यञ्च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविश्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे श्रीरञ्च मे लयश्च मे ऋतञ्च मे वृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवादश्च मे दीर्घायुष्वञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च मे सैनञ्च मे सुसा च मे सुदिनञ्च मे दुर्गच मे सुहृदा च मे पयश्च मे रसश्च मे घृतञ्च मे मधुच मे सग्दिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मावद्भिद्यञ्च मे रयिश्च मे राजश्च मे पुष्टञ्च मे पुष्टिश्च मे विभुच मे प्रभुच मे
बहुचमे भूयेष्टमे पूर्णञ्चमे पूर्णधरञ्चमे कृत्तिष्टमे कूयवाष्टमे अन्नञ्चमे क्षुष्टमे बृहयाष्टमे यवाष्टमे माषाष्टमे तिलाष्टमे मुग्धाष्टमे कल्पाष्टमे गोधूमाष्टमे मसुराष्टमे प्रियङ्गवाष्टमे अणवष्टमे श्यामकाष्टमे नीवाराष्टमे आस्माष्टमे मृत्तिकाष्टमे गिर्याष्टमे पर्वताष्टमे सिकताष्टमे वनस्पतिष्टमे हिरण्यञ्चमे यस्यञ्चमे शेषञ्चमे त्रपुष्टमे श्यामञ्चमे लोहञ्चमे अग्निष्टमा आपष्टमे विरुदष्टमे वोषधयष्टमे कृष्णपच्चञ्चमे कृष्णपच्चञ्चमे ग्राम्यष्टमे पशव आरण्यश्च यज्ञेन कल्पतां चित्तञ्चमे वित्तिष्टमे भूतञ्चमे भूतिष्टमे वस्तुमे वसतिष्टमे कर्मचमे सिद्धिष्टमे अर्धञ्चमा हेमष्टमे इतिष्टमे गतिष्टमे अग्निष्टमा इन्द्रष्टमे सोमष्टमा इन्द्रष्टमे सविताजमा इन्द्रष्टमे सरस्वती च मा इन्द्रष्टमे पूषा च मा इन्द्रष्टमे बृहस्पतिश्च मा इन्द्रष्टमे मित्रश्च मा इन्द्रष्टमे वरुणश्च मा इन्द्रष्टमे वस्ता च मा इन्द्रष्टमे धाता च मा इन्द्रष्टमे विष्णुश्च मा इन्द्रष्टमे अश्वनौ च मा इन्द्रष्टमे मरुतश्च मा इन्द्रष्टमे विश्वे च मे देवा इन्द्रष्टमे पृथिवी च मा इन्द्रष्टमे अंतरिक्षं च मा इन्द्रष्टमे टवल తీసురా च मा इन्द्रष्टमे दिशश्च मा इन्द्रष्टमे मूर्धा च मा इन्द्रष्टमे प्रजापतिश्च मा इन्द्रष्टमे अघोषश्च मे रश्मिश्च मे अदाभ्यश्च मे अधिपतिश्च मा उपागंसश्च मे अन्तर्यामश्च मे ऐन्द्रवायवश्च मे मैत्रावरुणश्च मे अश्विनश्च मे पितृस्थानश्च मे शुक्रञ्च मे मन्थी च मा अग्रयणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वनाथश्च मे ऋतुग्राहश्च मे पित्राहश्च मे ऐन्द्रज्ञश्च मे वैश्वदेवश्च मे मरुत्पतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्टश्च मे पार्थिवतनश्च मे आर्योजनश्च मे इद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्टियाश्च मे सृश्च मे सनसाश्च मे द्रावणाश्च मे स्वरवश्च मा उपवाराश्च मे अधिगणे च मे द्रोणकलशश्च मे वायव्यानि च मे भूतभृश्च मा अधवनीयश्च मे अग्निध्रं च मे हवित्थानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे ववृधश्च मे स्वगाताराश्च मे अग्निश्च मे धर्मं च मे अर्कच मे सूर्यश्च मे प्राणश्च मे अश्वमेधश्च मे पृथिवी च मे वितिश्च मे वितिश्च मे दौश्च मे सिद्धरिगङ्गुलोदिश्च मे यज्ञेन कल्पतामृश्च मे सामा च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मारुतं च मे रथं च मे अहोरात्रयो दृष्टा बृहद्रङ्गदे च मे यज्ञेन कल्पेतां गर्भाच्च मे वत्सा च मे त्रैविच्च मे त्रैवी च मे दित्यवादच्च मे दिक्पोही च मे पञ्चाविच्च मे पञ्चमी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाडच्च मे तुर्वोही च मे पश्चवाच मे पष्टोही च मा कुक्षा च मे वसा च मा वृषभश्च मे वेहश्च मे नग्वाञ्च मे धेनश्च मा आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पतां यानो यज्ञेन कल्पतां चतुर्यज्ञेन कल्पतागं स्तोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पताम् एकाच मे त्रिषष्ठ मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मा एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे పూజ అయిపోయిన తర్వాత ఆఖరిని దండం పెట్టుకుంటాం चतुष्टष्ट मे अष्टोज मे द्वादश च मे అంతే కదా ఏం చేస్తాం భగవంతుడికి మనం चतुर्विंशतिश्च मे ఏమో నేను ముందు నుంచి अष्टाविंशतिश्च मे పెడుతూనే ఉంటాను द्वाविंशतिश्च मे అప్పుడప్పుడు षट्विंशतिश्च मे అట్లాని కాదు चतुर्विंशतिश्च मे మామూలుగా అన్నీ చేసేసి ఆఖరిన अष्टादशाविंशतिश्च मे అంటే మనం ఇప్పుడు द्वादशप्रसवश्च అర్చన చేస్తాం అంటే పూజ చేస్తాం పూజ చేసిన తర్వాత यश्चिन्त्यश्चान्त्ययानशान्तश्च भवनश्च भुवनश्चाधिपतिश्च इडा देव हुर्मानुर्यज्ञ बृहस्पतिरुत्थामादानि
పోసేసి అప్పుడు గిన్నె పోస్తే గిన్నె తీసా అదే ఈ ప్లేట్లో ఇక్కడ వంట పోసేస్తే నేను కింద పోకుండా పొద్దుటికి అక్క అక్క ఇంకో గుడ్డ తీసుకురా ఊరికి కాళ్ళు అప్పుడు వరకు పెట్టుకోవటానికి ఇక్కడ ఉంది కదా అమ్మ అవి తీసేసాక కదా పాలు తీసేసాక ఒకసారి తీసుకోండి